नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम शन्नो मित्रश्शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। श्रीगुरुभ्यो नमः। तैत्तिरीयोपनिषदः ब्रह्मानन्दवल्यां सप्तमः अनुवाकः अद्य आरप्स्यते। तत्र मन्त्राः असद्वा इदमग्र आसीत् ततो वै सदजायत तदात्मानग्रः स्वयमकुरुत तस्मात् तत्सुकृतमुच्यत इति। यद्वै तत्सुकृतं रसो वै सः रसगुह्येवायं लब्ध्वानन्दी भवति वोह्येवान्या आप्कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति। यदा ह्येवैष एतस्मिन् दृश्येनात्म्ये निरुक्ते निलयने अभयं प्रतिष्ठां विन्दते अथ सोऽभयं गतो भवति। यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते अथ तस्य भयं भवति। तत्त्वेव भयं विदुषो अमन्वानस्य तदप्येष श्लोको भवति इति मन्त्राः। तस्य विवरणमारभ्यते। असद्वा इदमग्र आसीत्। तत्र ब्रह्म अस्ति न वा इति प्रश्नस्यैव समाधानम् इदानीम् अग्रे प्रवर्तते। हार्दाकाशे ब्रह्म उपलभ्यते इति दर्शयित्वा ब्रह्मणः अस्तित्वं प्रसादितं। तदेव पुनः इदानीम् अन्यविधया ब्रह्मणः अस्तित्वं निरूप्यते। असद्वा इदमग्र आसीत्। इदं जगत् अग्रे नाम सृष्टेः प्राक् असदासीत्। असत् नामकोऽर्थः असदिति व्याकृत नामरूप विशेष विपरीत रूपम् अविकृतं ब्रह्म उच्यते। अत्र असत् शब्देन ब्रह्मैव उच्यते। कथम् असत् ब्रह्म भवति? सत् खलु ब्रह्म इति चेत् असत् चेत् नाम वस्तुतः असत् शब्दस्य अर्थः तुच्छमिति सः अर्थः यदि स्वीक्रियते आसीदिति शब्दसम्बन्धः तस्य न भवति। आसीदिति सत्त्वसम्बन्धः असतः न भवति। तर्हि असदासीदित्युक्ते अत्र इदानीं येन रूपेण जगत् दृश्यते नाम्ना रूपेण च व्याकृतत्वेन अनुभूयते तद्रूपत्वं तस्य नासीत्। तद् इदानीं व्याकृतरूपेण दृश्यते, पूर्वं जगत् अव्याकृतनामरूपेण आसीत् इत्यर्थः। तथा च इदानीं सत्त्वेन दृश्यते जगदस्ति इति ज्ञायते, पूर्वं तु एवं न भासते स्म। यतः नाम्ना रूपेण च जगतः व्याकरणं नैव कृतमासीत्, अतः अव्याकृतमासीत्। पूर्वं कथमासीत्? एवं तु नासीत्। एवं नासीत् इत्यस्य कः आशयः? व्याकृतं नासीत्।
व्याकृतं नासीत् इत्युक्ते असदासीत् इत्युक्ते इदानीं यथा अनुभूयते तथा नासीत् इत्यर्थः, न तु असच्छब्दस्य तुच्छमिति वा शशशृङ्गतुल्यमिति वा नास्ति। असदिति व्याकृतनामरूपविशेष विपरीतरूपम्। इदानीं यद्रूपेण दृश्यते तद्व्यतिरिक्तत्वेन रूपेण, अर्थात् न व्याकृतनामविशेष विपरीतरूपेण आसीत्, तदेव अव्याकृतशब्देन उच्यते। अविकृतं ब्रह्म उच्यते, अर्थात् ब्रह्मरूपेणैव आसीत्, कारणरूपेणैव आसीत्। घटः सृष्टेः प्राक् मृद्रूपेण भवति, तद्वत् इदानीम् इदं जगदपि, दृश्यमानं जगदपि मृद्रूपेण तत्र ब्रह्मरूपेण आसीत्, कारणरूपेण आसीत् इत्यर्थः। न पुनरत्यन्तमेव असत्, तदेव अत्र निराक्रियते। अत्यन्तमेव असदत्र असच्छब्देन नोच्यते। तुच्छमिति नार्थः अत्र असदिति व्याकृतनामरूपविशेष विपरीतरूपम् अविकृतं ब्रह्म उच्यते। अत्र असच्छब्देन अव्याकृतप्रपञ्चः अव्याकृतत्वम् उच्यते इत्यर्थः। अव्याकृतरूपेण जगदासीत् इत्यस्य कः आशयः? इदानीं यथा नाम्ना रूपेण च व्याकृतं वर्तते जगत्, तद्विपरीतरूपेण आसीत्। विपरीतं नाम अव्याकृतरूपेण आसीत्। तर्हि अव्याकृतरूपं नाम किं जगतः? ब्रह्मैव। यथा घटस्य इदानीं दृश्यमानं यद्रूपं तद् व्याकृतरूपम् इत्युच्यते, तर्हि घटस्य अव्याकृतं रूपं नाम किं? मृत्तिका एव। तद्वत् जगतः अव्याकृतरूपं नाम ब्रह्मैव, तथा च अत्र अव्याकृतशब्देन ब्रह्मैव उच्यते। तथा च इदं जगत् सृष्टेः प्राक् ब्रह्मरूपेण आसीत्, न पुनरत्यन्तमेव असत्। तर्हि असच्छब्दस्य तुच्छमिति नार्थः। कुतः? यतः न हि असतः सज्जन्म अस्ति, असतः किमपि नोत्पद्यते। यदि अत्र असच्छब्दस्य तुच्छमिति यदि अर्थः स्वीक्रियते तस्य कारणत्वं स्वीकर्तव्यं। जगतः कारणम् असदिति वक्तुं न शक्यते, यतः किमपि असतः उत्पद्यते इति वक्तुं न शक्यते। असत् नाम वस्तुतः नास्त्येव, तथा च सर्वदा अविद्यमानस्य कारणत्वं कथं सम्भवति? स्वयमेव नास्ति, तर्हि कथम् अन्यत् सृजति? अतः अत्र असच्छब्दस्य तुच्छम् इति नार्थः। न हि असतः सज्जन्म अस्ति, असतः सदुत्पद्यते इति तु वक्तुं न शक्यते, यतः जगति सत्त्वम् अनुभूयते। जगदस्ति, आकाशः अस्ति, वायुरस्ति, तर्हि एवं रूपेण अस्तित्वम् अनुवर्तते इत्युक्ते तस्य कारणेऽपि तादृश अस्तित्वं नाम सत्त्वं भवेत्, तर्हि सदैव जगतः कारणं भवितुमर्हति, न तु तुच्छम्। अतः अत्र असच्छब्देन तुच्छमिति अर्थः न। इदमिति नामरूपविशेषवद् व्याकृतं जगत् अग्रे पूर्वं प्रागुत्पत्तेः ब्रह्मैव असच्छब्दवाच्यमासीत्। इदं जगन्नासीत् इति खलु उच्यते। प्रलयकाले इदं जगन्नासीत्, नासीदिति यदुच्यते तदेव अत्र असच्छब्देन उच्यते। तर्हि नासीत् इत्यनेन घटः पूर्वं नासीत् इत्यस्य कः आशयः? मृत्तिका एव आसीत् इत्यर्थः। तर्हि एवमेव अत्र जगत् सृष्टेः प्राक् नासीत्, नासीत् इत्यस्य कः आशयः? असत् इत्याशयः। किन्तु वस्तुतः सत्कार्यवादस्वीकारः अस्माभिः क्रियते इत्यतः यदि जगन्नासीत् तर्हि केन रूपेण किम् आसीत् इति चेत् जगतः कारणमासीत्। तत् कारणमेव इदानीम् असच्छब्दवाच्यं भवति। तथा च इदमिति नामरूपविशेषवद् व्याकृतं जगत्, इदम् इति अत्र अस्ति। असद्वा इदमग्र आसीत् इत्यनेन इदम् अग्रे, इदं नाम इदानीं प्रत्यक्षादिप्रमाणेन विषयीक्रियमाणं यत् नाम्ना रूपेण च व्याकृतम्, अनन्तरं विशेषवत् विशिष्टं यत् जगत् व्याकृतं नाम नाम्ना रूपेण च विशिष्टं यत् जगत् व्याकृतं जगत् अग्रे, अग्रे नाम सृष्टेः पूर्वं, प्राक्, उत्पत्तेः प्राक् इत्यर्थः। उत्पत्तेः प्राक् ब्रह्मैव असच्छब्दवाच्यमासीत्, ब्रह्मैव आसीत्, कारणमेव आसीत्। तथा च असच्छब्दवाच्यमासीत्। असच्छब्दवाच्यं नाम जगन्नास्ति इत्यस्य, नास्ति इत्यस्य कः आशयः? असद् इत्यर्थः। तर्हि नासीत् इत्यनेन किमुच्यते? कारणरूपेण आसीत् इत्याशयः भवति। घटो नासीत् इत्यस्य
घटः मृत्तिकारूपेण आसीदित्येव आशयः भवति। यथा कारणमपि नास्ति इति वक्तुं न शक्यते खलु। कार्यं नास्ति चेदपि कारणं तु भवत्येव, स्वकारणे कार्यं तु अस्ति एव, यतः सत्कार्यवादः अभ्युपगम्यते। तथा च सृष्टेः प्राक् कार्यं कारणरूपेण भवति इति वाद एव सत्कार्यवादः। तस्मिन् मते तावत् जगन्नासीत् घटः नासीत् इत्यस्य कः आशयः भवति? घटः नासीत् इत्युक्ते मृत्तिकारूपेण आसीत्, नाम्ना रूपेण च व्याकृतं नासीत् इत्याशयः। अतः ब्रह्म असदिति शब्दवाच्यं भवति सृष्टेः प्राक्। ततः असतः, ततः ततो वै सदजायत इति मन्त्रः। ततः नाम तस्मात् इत्यर्थः। ततः नाम कस्मात्? असतः। असतः नाम असच्छब्दवाच्यात् ब्रह्मणः वै सत् प्रविभक्त नामरूप विशेषम् अजायत उत्पन्नम्। ततः सतः, तस्मात् सतः सत् प्रविभक्त नामरूप विशेषम, प्रविभक्त नामरूप विशेषम नाम नामना रूपेण च व्याकृतं यत् विशिष्टं यत् तत् अजायत उत्पन्नम। नाम एवं रूपेण दृश्यमानं यत् जगत् तत् असतः उत्पन्नम। असतः नाम प्रलयकाले असच्छब्दवाच्यं यत् ब्रह्म तत् ततः इदं नाम्ना रूपेण च व्याकृतं जगत् उत्पन्नम। किं ततः प्रविभक्तं कार्यमिति पितुरिव पुत्रः। तर्हि सा सृष्टिः किं रूपा? यथा पितुः पुत्रः उत्पद्यते तद्वत् ततः कार्यं प्रविभक्तं वा? नाम तस्मात् सतः, तस्मात् ब्रह्मणः इदं नाम्ना रूपेण च व्याकृतं जगत् यथा पितुः पुत्रः प्रविभज्यते तद्वत् प्रविभक्तो वा, प्रविभक्तं वा जगत्? नेत्याह, नास्ति इति निराक्रियते। तथा न। तदसच्छब्दवाच्यं स्वयमेव आत्मानमेव अकुरुत कृतवत्। अर्थात् अन्येन अन्यस्य उत्पत्तिः दृश्यते लोके, पित्रा पुत्रस्य उत्पत्तिः, न तथा ब्रह्म जगतोः भेदो वर्तते, अत्यन्तभेदः अत्र नास्ति। तर्हि कथं? तदसत्, तदसच्छब्दवाच्यं ब्रह्म स्वयमेव आत्मानमेव अकुरुत, तदेव उच्यते तदात्मानं स्वयम् अकुरुत इति मन्त्रः। तदात्मानं, तत् तद् नाम तदसच्छब्दवाच्यं यद्ब्रह्म आत्मानं स्वात्मानं स्वयम् अकुरुत, साधनान्तराणि अनपेक्ष्य सृष्टिमकुरुत, स्वयमेव अकुरुत कृतवत्। स्वयमेव साधनान्तराणि विनैव इदं जगत् सृष्टवत्। यस्मादेवं तस्मात् तद् ब्रह्मैव सुकृतं स्वयं कर्तृ उच्यते। यस्मादेवं, यतः स्वयं निस्साधनकं ब्रह्मैव इदं जगत् सृष्टवत्, नाम जगद्रूपेण विवर्तते इत्याशयः। तथा च यस्मादेवं तस्मात् ब्रह्मैव सुकृतं, सुकृतम् इत्युच्यते, स्वयं कर्तृ उच्यते। सुकृतशब्देन अत्र तत्र स्वकृतम् इत्यर्थः व्याख्यातः। कथम् इत्युक्ते सु नाम शोभनमित्यर्थः, शोभनार्थे सु इति तत्र प्रयुज्यते। शोभनं कृतं, कृतं नाम कर्तृर्थः अत्र स्वीक्रियते, कृतशब्देन कर्तृ इति स्वीक्रियते, स्वयं कर्तृ इति अर्थः आयाति। कथम् इति चेत् सु नाम शोभनं, शोभनं कदा भवति इति चेत् कर्तुः स्वातन्त्र्ये सति भवति, तथा च स्वतन्त्रः कर्ता, तादृशस्वातन्त्र्यं तस्य शोभनम् इत्याशयेन सु इति शब्दः प्रयुक्तः। कृतम् इत्यस्य तत्र क्त प्रत्ययः यद्यपि वर्तते तस्य कर्तृर्थं स्वीकृत्य सुकृतम् इत्यस्य स्वयं कर्तृ इति शब्दः इति अर्थः स्वीक्रियते। तथा च इदं ब्रह्म स्वयं कर्तृ वर्तते अस्य जगतः इत्याशयः। तथा च स्वयं कर्तृब्रह्मेति प्रसिद्धं लोके सर्वकारणत्वात्। जगति यद्यद्वर्तते तेषां सर्वेषामपि कारणं ब्रह्मैव, अतः स्वयं कर्तृब्रह्म इति लोके प्रसिद्धम् सर्वकारणत्वादेव। यस्माद्वा अथवा व्याख्यानान्तरम् उच्यते स्वयम् अकरोत् सर्वं सर्वात्मना तस्मात् पुण्यरूपेणापि तदेव ब्रह्म कारणं सुकृतमुच्यते। सुकृतशब्दस्य लोके पुण्यमित्यर्थो वर्तते। तर्हि पुण्यं नाम किं भवति? पुण्यफलं यद्भवति स्वर्गादिकं वा सुखादिकं वा तेन साकं सम्बन्धं जनयति पुण्यं कर्म। अतः पुण्यं नाम कर्म, सः कर्मविशेषः किं करोति?
पुण्यादिफलैः सह अस्मान् संयुनक्ति संयोजयति सम्बन्धं जनयति अतः यस्माद्वा स्वयम् अकरोत् सर्वं सर्वात्मना स्वयम् अकरोत् यस्मात् तस्मात् पुण्यरूपेणापि तदेव ब्रह्म कारणं तथा च पुण्यापुण्ये लोके वर्तेते तदपि ब्रह्मरूपमेव इति कृत्वा तादृशपुण्यापुण्ये किं कुरुतः अस्मान् तत्र संयोजयतः अतः तत्र पुण्यकर्मणः फलेन पापकर्मणः फलेन च अस्मान् संयोजयतः इति कृत्वा ब्रह्म कारणं सुकृतम् उच्यते अतः ब्रह्म कर्मफल संबंध कारणम् इत्यर्थः कर्मफल संबंध कारणमपि ब्रह्मैव तथा च कर्मफल दातृ इत्यर्थः तत्तज्जीवस्य कर्मफल दातृ ब्रह्मैव अतः सुकृतम् इति शब्देन उच्यते सुकृतं नाम कर्म तत् वस्तुतः कर्मफल दातृ ब्रह्म इति कृत्वा ब्रह्मण्येव सुकृत शब्दस्य प्रयोगः सर्वथापि तु फलसंबंधादि कारणं सुकृत शब्दवाच्यं प्रसिद्धं लोके सर्वथापि तु फलसंबंधादि कारणं तत्र सुकृत शब्देन किमुच्यते लोकेपि पुण्यमुच्यते पुण्यं नाम कोऽर्थः पुण्यफलस्य संबंधकारणम् इत्यर्थः तथा च सुकृत शब्दवाच्यं किं भवति फलसंबंधादि कारणं यत् नाम कर्म तदेव अत्र सुकृतमित्युच्यते लोके तदेव ब्रह्म इत्यर्थः ब्रह्म सुकृतफलस्यापि फलदातृ इति कृत्वा ब्रह्मैव सुकृतमित्युच्यते यदि पुण्यं यदि वा अन्यत् सा प्रसिद्धिः नित्ये चेतनवत् कारणे सति उपपद्यते तर्हि फलदातृत्वं कस्य सम्भवति अचेतनस्य कस्यचित् न सम्भवति कुतः पुण्यं वा अथवा यदि वा अन्यत् नाम पापं वा सा प्रसिद्धिः नित्ये चेतनवत् कारणे अर्थात् फलदातृत्वेन रूपेण चेतनस्यैव फलदातृत्वं सम्भवति न तु अचेतनस्य कस्यचित् अतः सा प्रसिद्धिः नित्ये नित्यं स्यात् तत् यतः नित्यः प्रपञ्चः तस्य नियन्ता नित्यः एव स्यात् तथा च प्रसिद्धिः नित्ये चेतनवत् कारणे अपि च चेतनमपि स्यात् तत् कारणम् अतः फलदातृत्वं तत् चेतनस्यैव धर्मः इति कृत्वा तादृश चैतन्यं तस्य स्यात् चेतनवत् कारणं तत् स्यात् अतः तदानीमेव सति उपपद्यते तस्मिन् सत्येव उपपद्यते चेतने सत्येव कारणस्य कारणं चेतने सत्येव तस्य फलदातृत्वं सम्भवति तस्मादस्ति तद्ब्रह्म सुकृतप्रसिद्धेः अर्थात् अत्र सुकृतशब्दवाच्यत्वप्रतिपादने तात्पर्यं नास्ति अपि तु सुकृतशब्दवाच्यत्वदर्शनेन तादृशं ब्रह्म वर्तते अस्ति नाम कर्मफलदातृ किञ्चित् भवेत् नो चेत् कर्मफलस्य अनुभवो न भवति यदि कर्मफलानुभवः न स्यात् तदानीं कर्मफल अनुभव भूमिः या वर्तते अयं संसारः तस्यापि संसारस्य सृष्टिः न स्यात् तथा च सृष्टिं दृष्ट्वा तस्य कारणीभूतकर्म तेन तत्कर्मफलस्य दातृ किञ्चित् वर्तते इति ज्ञायते तस्मादेव ब्रह्म अस्ति इति प्रसिद्ध्यति इति एवं रूपेण ब्रह्मणः अस्तित्वप्रसाधनाय सुकृतशब्दवाच्यत्वं ब्रह्मणः उच्यते न तु ब्रह्मणः सुकृतशब्दवाच्यत्वबोधने तस्य तात्पर्यम् इति ज्ञातव्यम् तस्मात् अस्ति तद्ब्रह्म सुकृतप्रसिद्धेः तर्हि सुकृतम् इति किञ्चित् वर्तते तत्प्रसिद्धेरेव हेतोः तस्य फलस्य दातृत्वेन रूपेण तत्र ब्रह्म वर्तते इति ज्ञायते पुनः विधान्तरेण ब्रह्मणः अस्तित्वं प्रसादयति कथं यद्वै तत् सुकृतं रसो वै सः रसगुह्येवायं लब्ध्वानन्दे भवति मोह्येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति इतश्च अस्ति इतश्च ब्रह्म वर्तते हेत्वन्तरं प्रदर्श्यते ब्रह्म इतोपि कारणात् वर्तते कुतः रसत्वात् रसत्वात् नाम आनन्दत्वात् इत्यर्थः रसशब्दस्य अत्र आनन्दः इत्यर्थः तत्र मधुराम्लादिषड्रसः अत्र न स्वीक्रियते अपि तु रसो नाम आनन्दः कुतः रसत्वप्रसिद्धिः ब्रह्मणः इत्यतः यद् रसो वै सः यद्वै तत् सुकृतं नाम रसो वै सः रसो नाम तृप्तिहेतुः आनन्दकरः अर्थात् रसो नाम अत्र
आनन्दकरः आनन्दहेतुः इत्यर्थः। तथा च रसो नाम तृप्तिहेतुः आनन्दकरः मधुराम्लादिः प्रसिद्धो लोके रसमेव अयं लब्ध्वा प्राप्य आनन्दी सुखी भवति। अर्थात् मधुराम्लादि षड्रसेष्वपि रसत्वप्रसिद्धिरस्ति। तत्कुतः? यतः मधुराम्लादिरसाः तत्र आनन्दजनकाः आनन्दकारणीभूताः इत्यस्मादेव हेतोः मधुराम्लादिषु षड्रसेषु रसत्वप्रसिद्धिर्वर्तते। अतः अत्र आनन्दजनकत्वमिति सामान्येन ब्रह्मणि रसशब्दप्रयोगः गौण्यावृत्त्या क्रियते। तदेव गुणः इत्यर्थः। स कः गुणः? यद्यपि अयं रसशब्दप्रयोगः गौणः, तर्हि गुणः कः? तृप्तिहेतुत्वम् इति गुणः। तथा च तृप्तिहेतुत्वं ब्रह्मण्यपि वर्तते, मधुराम्लादिरसेषु वर्तते। अतः रसत्वं ब्रह्मणि तत्र गौणेन रूपेण नाम गौण्यावृत्त्या प्रयुज्यते। रसो नाम तृप्तिहेतुः आनन्दकरः मधुराम्लादिः प्रसिद्धो लोके रसमेवायं लब्ध्वा प्राप्य आनन्दी सुखी भवति। अयं नाम जीवः रसमेव आनन्दमेव प्राप्य आनन्दी सुखी भवति। तर्हि सुखमेव प्राप्य खलु आनन्दं प्राप्य आनन्दजनकं प्राप्य आनन्दं प्राप्नोति, सुखी भवति, स्वयमपि सुखी भवति। न असतः आनन्दहेतुत्वं दृष्टं लोके, अर्थात् सद्रूपं ब्रह्म प्राप्यैव अयं जीवः स्वयं आनन्दी भवति। अपि तु न असतः असत् प्राप्य सः आनन्दहेतु नाम आनन्दहेतु असतः आनन्दहेतुत्वं न दृष्टं लोके। असत् स्वयम् अविद्यमानं यत् तद् आनन्दहेतुर्भवति इति नैव दृष्टं लोके इत्यतः अत्र आनन्दहेतुत्वम् असतः नास्ति, अपि तु सतः एव वर्तते। बाह्यानन्दसाधनरहिताः अपि अनीहाः निरेषणाः ब्राह्मणाः बाह्यरसलाभादिव सानन्दाः दृश्यन्ते विद्वांसः नूनं ब्रह्मैव रसस्तेषाम्। तर्हि ब्रह्मैव रसश्चेत् तर्हि अनेन रसेन सर्वोऽपि लोकः आनन्दितः स्यात्। तत्र दृष्टान्तः प्रदर्श्यते। सत्यं बाह्यानन्दसाधनरहिताः अपि अनीहाः, यदि ब्रह्मैव रसः तर्हि निस्साधनाः अपि आनन्दिताः भवेयुः। तत्र दृष्टान्तोऽस्ति वा इति प्रश्नः तदानीमुच्यते सत्यमस्ति। कथमस्ति? तत्र ब्राह्मणाः नाम ब्रह्मज्ञानिनः तेषां सकाशे किमपि नास्ति चेदपि नाम निस्साधनाः ते, ससाधनाः वयं बाह्यविषयेषु सक्ताः सन्तः बाह्यविषयानन्दं प्राप्तुं नानाविधानि साधनानि आश्रयामहे। किन्तु ब्रह्मज्ञानिनस्तु तेषां सकाशे किमपि नास्ति, तथापि साधनरहिताः ते, तथापि बाह्यानन्दसाधनरहिताः नाम समाधिस्थाः इत्यर्थः। बाह्यानन्दसाधनानि कानि? इन्द्रियाणि, मनः अथवा अन्यत् साधनं, भोजनं, निद्रा इत्यादि यानि साधनानि भवन्ति तानि सर्वाणि साधनानि तेषां सकाशे न सन्ति। अर्थात् समाधिस्थाः यदा भवन्ति तदानीम् इन्द्रियाणि कार्यं न कुर्वन्ति, मनः कार्यं न करोति, एवं खलु। नाम तत्र यथा बाह्यविषयेषु सक्तं न भवति, तथापि बाह्यानन्दसाधनरहिताः अपि अनीहाः, इच्छारहिताः, निरेषणाः, एषणारहिताः सन्तः ब्राह्मणाः बाह्यरसलाभादिव, यथा वयं बाह्यरसलाभेन आनन्दिताः भवेम तद्वत् सानन्दाः दृश्यन्ते। निस्साधनाः अपि सन्तः ब्रह्मज्ञानिनः आनन्दिनो दृश्यन्ते। विद्वांसः नाम ब्रह्मज्ञानिनः इत्येव अर्थः। विद्वान् जानाति इति। किं जानाति? ब्रह्म जानाति। तथा च विद्वांसः नूनं ब्रह्मैव रसस्तेषां। तर्हि तादृशानां विदुषां स्वयम् आनन्दवताम् आनन्दस्वरूपिणां रसः कः? ब्रह्मैव रसः। कुतः? ते स्वात्मानं ब्रह्मत्वेन जानन्ति, ब्रह्म दृष्टवन्तः, ब्रह्म साक्षात्कारं प्राप्तवन्तः, साक्षात्कृतब्रह्माणः ते सर्वेपि इति कृत्वा तादृश ब्रह्मानन्द एव ते, ब्रह्मानन्दस्वरूपमेव ते प्राप्तवन्तः इत्यतः ब्रह्मैव रसः तेषाम्। तस्मात् अस्ति तत् तेषाम् आनन्दकारणं रसवद् ब्रह्म। तथा च विदुषां या आनन्दानुभूतिः साधनरहिताः सन्तोऽपि यथा आनन्देन वर्तन्ते, तत्र कारणं ब्रह्मैव रसः। तादृश ब्रह्म रूप आनन्दकारणं वर्तते इति कृत्वा
ब्रह्मणः अस्तित्वं पुनः सिद्ध्यति। तथा च ब्रह्मणः अस्तित्वसाधने रसोऽपि विदुषाम् आनन्दोऽपि तत्र लिङ्गं भवति। तस्मात् अस्ति तत्तेषाम् आनन्दकारणं रसवद् ब्रह्म। रसवद् ब्रह्म नाम तत्र आनन्दरूपं ब्रह्म इत्यर्थः। इतश्च अस्ति, पुनः हेत्वन्तरम् उच्यते। कुतः? प्राणनादिक्रियादर्शनात्। ब्रह्म इतोपि कारणाद् वर्तते। कुतः? प्राणनादिक्रियादर्शनात्। जीव प्राणधारण इति धातुः, तथा च प्राणान् धरामः वयम्, अत एव वयं प्राणिनः। तथा च प्राणधारणं प्राणधारणम् इति एका क्रिया वर्तते। एषा क्रिया दृश्यते सर्वेषु प्राणिषु। अयमपि हि पिण्डो जीवतः प्राणेन प्राणिति अपानेन अपानिति। अयमपि पिण्डः नाम इदं यत् शरीरं तदपि जीवतः यदा जीवति तदानीं प्राणेन प्राणिति अपानेन अपानिति। अर्थात् प्राणापानव्यानोदानसमानाः इति याः पञ्चवृत्तयः, तादृशपञ्चवृत्तीनां क्रियाः सर्वदा भवन्ति यदा एषः प्राणः अस्मिन् शरीरे तिष्ठति। तथा च अयमपि पिण्डः इदानीं प्राणधारणं कुर्वन् वर्तते इत्यतः प्राणेन प्राणिति अपानेन अपानिति, प्राणापानादि क्रियां करोति इत्यर्थः। एवं वायवीयाः इन्द्रियकाश्च चेष्टाः संहतैः कार्यकरणैः निर्वर्त्यमानाः दृश्यन्ते। एताः सर्वापि चेष्टाः क्रियाः वायवीयाः इन्द्रियकाश्च, वायवीया नाम प्राणापानादि पञ्चवृत्तयः वा भवेयुः, ऐन्द्रियकाः अपि भवेयुः। ऐन्द्रियक नाम इन्द्रियाणां ये व्यापाराः ते सर्वेपि व्यापाराः अथवा क्रियाः अथवा चेष्टाः संहतैः कार्यकरणैः अर्थात् कार्यकरणसङ्घातेन निर्वर्त्यमानाः दृश्यन्ते। एताः क्रियाः कदा सम्भवन्ति? कार्यकरणसङ्घातेनैव एताः क्रियाः निर्वर्त्यन्ते। कार्यकरणसङ्घातो नाम समूहः, सङ्घातपरार्थन्यायः इति तत्र साङ्ख्यकारिकायामपि आगतं। तर्हि सङ्घातो नाम अवयवसमूहः। तथा च अत्र कार्यमपि वर्तते, कारणञ्च वर्तते। अंतःकरणं कारणम्, अज्ञानं च कारणम्, अन्यत् सर्वमपि कार्यं। तथा च देहस्य ये अवयवाः ते करणभूताः, अनन्तरं कार्यभूताः, अनन्तरं कारणञ्च तावत् अन्तःकरणम् अथवा अज्ञानं, करणं तावत् अन्तःकरणम् इति स्वीकर्तुं शक्यते। तथा च अत्र कार्यकरण इत्यस्ति। कार्यं नाम शरीरं, करणं नाम अन्तःकरणम्। एतादृश कार्यकरणैः निर्वर्त्यमानाः दृश्यन्ते। अर्थात् प्रत्यक्षादिज्ञानानि, तादृशज्ञानेन या प्रवृत्तिः तस्याः प्रवृत्तेः यत् फलम्, एतत् सर्वमपि सङ्घातेन केनचिदेव निर्वर्त्यमानं दृश्यते। असंहतस्य अर्थात् एतादृश देह प्राण मनो बुद्ध्यादिभिः असंहतः यः वर्तते तस्य एताः क्रियाः नैव दृश्यन्ते। अतः कार्यकरणैः निर्वर्त्यमानाः प्राणनादिक्रियाः दृश्यन्ते। तच्च एकार्थवृत्तित्वेन संहननं न अन्तरेण चेतनम् असंहतं सम्भवति। तच्च नाम एतादृश प्राणनादिकर्म यद्वर्तते तत् एकार्थवृत्तित्वेन संहननम्। अर्थात् एकार्थवृत्तित्वेन नाम कञ्चिदेकम् अर्थम् अथवा किञ्चिदेकं फलम् उद्दिश्य सर्वेपि अवयवाः संहततया एकार्थतया प्रवर्तन्ते, युगपत् प्रवर्तन्ते। अर्थात् एकम् अर्थम्, एकं प्रयोजनं यदि साधनीयमस्ति तत्प्रयोजन साधनाय यद्यत् कर्तव्यं तत् सर्वमपि युगपत् देहगत अवयवैः इंद्रियैः समग्र शरीर अवयवैः क्रियते। तथा च कार्यकरणसङ्घातेनैव काचित् क्रिया किञ्चिदुद्देशेन केनचिदुद्देशेन निर्वर्त्यते। अतः तच्च एकार्थवृत्तित्वेन समान वृत्ति, अत्र एका अर्थो नाम प्रयोजनं, वृत्तिर्नाम क्रिया। तथा च एकं प्रयोजनमुद्दिश्य समान क्रिया नाम तदपेक्षित उद्देश प्राप्त्यर्थं याः क्रियाः निर्वर्तनीयाः तादृश एकार्थवृत्तित्वेन संहननं नाम संयोजनं नान्तरेण चेतनम् असंहतं सम्भवति। चेतनं विना अचेतनस्य एवं एकार्थवृत्तित्वं तदर्थं संहननं न सम्भवति। तर्हि चेतने सत्येव इदं सर्वं सम्भवति। यदि अचेतनस्यापि अभविष्यत् तर्हि मृतशरीरेपि एवं रूपेण क्रियाः दृश्येरन्, तथा क्रियास्तु न दृश्यन्ते मृतशरीरे। अतः ज्ञायते
चेतनस्य संयोगेनैव चेतनस्य एव संहनने कारणत्वं वर्तते। अतः कार्यकरणसङ्घातेन चेतनवता एव कार्यकरणसङ्घातेन एताः प्राणनादिक्रियाः दृश्यन्ते इति कृत्वा अत्र अस्मिन् शरीरे अस्मिन् पिण्डे नाम इदानीम् एतत् शरीरमेव इदानीं पक्षत्वेन स्वीकृतं तर्हि अयं च पिण्डः प्राणनादिक्रियावान् दृश्यते। अतः चेतनरूपकारणस्य अभावे एतेषां सर्वेषां संहननं न सम्भवति इत्यतः प्राणनादिक्रियाकारणीभूत अवयवादि कार्यकरणादि संहनन कारणीभूतं यत् चेतनं तत् ज्ञातुं शक्यते तदनुमीयते इत्यर्थः। तथा च तच्च एकार्थवृत्तित्वेन संहननं नान्तरेण चेतनम् असंहतं सम्भवति अन्यत्र अदर्शनात् तदेव उच्यते व्यभिचारः प्रदर्श्यते नाम असंहतस्य अथवा अचेतनवतः शरीरस्य न सम्भवति क्रिया इत्यर्थः। नाम मृतशरीरे एताः क्रियाः न दृश्यन्ते कुतः यतः कार्यकरणसङ्घातः तत् कारणीभूत नाम संहननकारणीभूतचेतनश्च तत्र न वर्तते इत्यर्थः। तदाह यद्यदि तदेव उच्यते रसो वै सः रसगुह्येवायं लब्ध्वा आनन्दी भवति कोह्येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात्। अर्थात् कोह्येव कः हि एव अन्यत् कोह्येव अन्यात् कः प्राण्यात् कः प्राण्यात् इत्यादि तदेव उच्यते एषः आकाशे परमे व्योम्नि गुहायां निहितः आनन्दः न स्यात्। अर्थात् यदेष आकाश आनन्दो न स्यात् इत्यर्थः। यदि एषः आकाशः आनन्दः आनन्दरूपं ब्रह्म आकाशो नाम अत्र व्यापकमित्यर्थे अर्थं स्वीकृत्य आकाशो नाम अत्र भूताकाशः न अपि तु परम व्यापकीभूतं यद् ब्रह्म अथवा आनन्दस्वरूपं यद् ब्रह्म तस्य अभावे यदि एतादृशः आनन्दरूपं ब्रह्म यदि न स्यात् यदि नाभविष्यत् तर्हि कोह्येव अन्यात् कः प्राण्यात् को वा प्राणिति को वा जीवनकर्म करोति तदेव उक्तम् अन्यत्र अदर्शनादिति। एषः आकाशे परमे व्योम्नि गुहायां निहितः आनन्दः परमाकाशे अत्र आकाश इति शब्दः अतएव उक्तः यदेष आकाश आनन्दः इत्युक्ते परमाकाशे निहितः यः आनन्दो ब्रह्म तद्यदि न स्यात् तद्यदि न भवेत् को ह्येव लोके अन्यात् नाम अपानचेष्टां कुर्यात्। पूर्वं प्राणनचेष्टा इत्युक्तम् अग्रे प्राणनचेष्टा वर्तते इदानीं प्रथमम् अपानचेष्टा उक्ता तथा च अन्यात् नाम अपानचेष्टां कः वा कुर्यात् कः प्राण्यात् प्राणनकर्म वा कः कुर्यात् प्राणनं वा कः कुर्यात् तस्मात् अस्ति तद्ब्रह्म अतः तद्ब्रह्म वर्तते इति प्राणनकर्मलिङ्गेनापि तज्ज्ञायते। अर्थात् पूर्वं तत्र सुकृत शब्दवाच्यत्वादपि हेतोः ब्रह्मणः अस्तित्वं प्रसादितम् इदानीं तत्र प्राणनकर्म लिङ्गेनापि ब्रह्मणः आनन्दरूप प्राप्ति आनन्दस्य प्राप्त्यापि तत्र ब्रह्मणः अस्तित्वं प्रसादितम् इदानीं प्राणनकर्मलिङ्गेन ब्रह्मणः साधनं कृतम्। कः प्राण्यात् प्राणनं वा कुर्यात् तस्मादस्ति तद्ब्रह्म। यदर्थाः कार्यकरणप्राणनादिचेष्टाः तत्कृतः एव च आनन्दः लोकस्य। कुतः आनन्दः लोकस्य यदर्थाः कार्यकरणप्राणनादिचेष्टाः यदर्थाः प्राणनादिचेष्टा अर्थात् यस्य जीवस्य कृते प्राणनादिचेष्टाः क्रियन्ते तत्कृत एव आनन्दः लोकस्य। तत्कृतः नाम तादृशजीवस्य स्वरूपभूतस्य ब्रह्मणः एव आनन्दः लोकस्य। कुतः एष ह्येव तत्र एष ह्येव आनन्दयाति इत्यस्ति मन्त्रः। एष ह्येव परः आत्मा आनन्दयाति आनन्दयति तत्र आनन्दयाति इति छान्दसं दैर्घ्यं तत्र आनन्दयति इति लौकिकसंस्कृते भवति। तथा च आनन्दयाति इत्यस्य अर्थाशयः आनन्दयति सुखयति आनन्दयति। एष ह्येव परः आत्मा यः वर्तते जीवस्वरूपभूतः हार्दाकाशे उपलभ्यमानः स एव सर्वान् आनन्दयति सर्वान् सुखयति।
लोकं धर्मानुरूपं तर्हि सर्वान् सुख इत्यस्य कः आशयः सर्वे सुखिनः न सन्ति खलु अत्र केचन दुःखिनोऽपि सन्ति कदाचित् सुखिनः एव दुःखिनो भवन्ति इति चेत् सत्यं तत्तत् कर्मानुसारं तेषां तेषां तत्र सुखस्य प्रमाणं निर्दिष्टं भवति तत् सुखदातृत्वं तु ब्रह्मणः एव अतः ब्रह्म आनन्दरूपमिति कृत्वा तत्तत् कर्मवशात् तेषां तेषां आनन्दप्रमाणस्य निर्धारणं भवति तत्फलदातृत्वं तु ब्रह्मणः एव यतः ब्रह्म आनन्दरूपमिति कृत्वा यत्किञ्चिद्वा तैः आनन्दः अनुभूयते स च आनन्दः ब्रह्मानन्दात् अभिन्न एव स एव आत्मा आनन्दरूपः अविद्यया परिच्छिन्नः विभाव्यते प्राणिभिः इत्यर्थः स एव आत्मा यः परः आत्मा हार्दाकाशे उपलभ्यते सः आनन्दरूपः सन् अविद्यया परिच्छिन्नः यद्यपि सः आनन्दरूपः तथापि कुतः संसारे दुःखमनुभूयते यतः अविद्यया परिच्छिन्नः सः इदानीं यद्यपि अपरिच्छिन्नः आनन्दरूपः तथापि हार्दाकाशरूपेण तादृश आकाशेन सः परिच्छिन्नो वर्तते इति कृत्वा ईश्वरो भूत्वापि शोचति अतः मग्नो वपुषि शोचति अनीश्वरो भूत्वा मग्नः वपुषि शोचति इति अन्यत्र उच्यते तथा च परिच्छिन्नः अपरिच्छिन्नोऽपि परिच्छिन्न इव भूत्वा अज्ञानवशात् प्राणिभिर्विभाव्यते प्राणिभिः अनुभूयते दुःखित्वादिकम् अनुभूयते वस्तुतः सः आनन्दरूपः इतोपि हेत्वन्तरनिर्देशेन ब्रह्मणः अस्तित्वं साध्यते कस्सः भयाभयहेतुत्वं भयाभयहेतुत्वेन लिङ्गेनापि ब्रह्म वर्तते इति ज्ञायते कथं यदा ह्येवैष एतस्मिन्न दृश्ये अनात्म्ये अनिरुक्ते अनिलयने अभयं प्रतिष्ठां विन्दते अथ सोऽभयं गतो भवति यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते अथ तस्य भयं भवति तत्त्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति भयाभयहेतुत्वादे अपि हेतोः ब्रह्मणः अस्तित्वं ज्ञायते भयाभयहेतुत्वात् विद्वदविदुषो भयं तत्र अभयं विदुषः भयम् अविदुषः तथा च विद्वदविदुषोः अभयभयाभ्यां हेतुभ्यां ब्रह्मणः अस्तित्वं ज्ञायते भयाभयहेतुत्वात् विद्वदविदुषोः अस्ति तद्ब्रह्म तेन कारणेन तेन लिङ्गेन किं ज्ञायते ब्रह्मणः अस्तित्वं ज्ञायते सद्वस्तु आश्रयणेन हि अभयं भवति सद्वस्तुनः आश्रयणेन अभयं भवति न असद्वस्तु आश्रयणेन भयनिवृत्तिरुपपद्यते असत् स्वयम् अभावरूपमिति कृत्वा तस्मात् भयनिवृत्तिः न भवति सद्वस्तुनः प्राप्त्या एव भयं भवति अभयं भवति इत्यर्थः कथम् अभयहेतुत्वम् इत्युच्यते कथं सतः अभयहेतुत्वं तद्विव्रियते यदा ह्येव यस्मात् एषः साधकः एतस्मिन् ब्रह्मणि किं विशिष्टे अदृश्ये तत्र यदा ह्येषः साधकः यदा ह्येव एषः इत्यस्ति यदा हि एव एषः एषः नाम एषः साधकः यदा तु अस्मिन् नाम किं रूपे ब्रह्मणि किं विशिष्टे ब्रह्मणि अदृश्ये अदृश्यमिति विशेषणं ब्रह्मण अदृश्यं नाम कोऽर्थः दृश्यं नाम द्रष्टव्यं विकारः दर्शनार्थत्वात् विकारस्य तथा च विकारस्य दर्शनार्थत्वात् दृश्यं नाम विकारः कार्यभूतं मिथ्या न दृश्यम् अदृश्यम् अविकारः अविकृतम् अकार्यभूतम् इत्यर्थः तथा च न दृश्यम् अदृश्यम् अविकारः इत्यर्थः एतस्मिन् अदृश्ये अविकारे अविषयभूते अनात्म्ये अशरीरे यस्माददृश्यं तस्मादनात्म्यं यस्मादनात्म्यं तस्मादनिरुक्तम् अर्थात् एतादृश अदृश्ये अदृश्ये नाम विकाररहिते अविकृते अविकारे अविषयभूते यद् अविकारभूतं तत् अविषयं भवति तथा च अविषयभूते विशेषो हि निरुच्यते विशेषश्च विकारः नाम ततः प्राक् अशरीरे यस्माददृश्यं तस्मादनात्म्यम् अनात्म्यं नाम अशरीरम् इत्यर्थः यस्माद् अशरीरम् अत एव अनिरुक्तं नाम निर्विशेषम् इत्यर्थः शरीरादिकं नास्ति गुणधर्मादिकं नास्ति क्रियादिकं नास्ति अतएव ब्रह्म निर्विशेषम् विशेषो हि निरुच्यते
नाम यः विशेषः सः निरुच्यते, इदमस्ति एवमस्ति इत्यादि रूपेण। विशेषश्च विकारः, विशेषो नाम कः, विकार एव विशेषः। यत् जायते, यत् भावविकारादिसहितं रूपरसगन्धादिसहितम् अथवा गुणक्रियादिसहितं नाम विक्रियते, तदेव विकारः, स एव विशेषः। तस्यैव निर्वचनम् अथवा तत्र तदेव निरुच्यते, अस्ति एवमस्ति इत्यादि रूपेण। यस्य तादृशविशेषाः न सन्ति, गुणक्रियादयः न सन्ति, तद् एवमस्ति इति वक्तुमपि न शक्यते। अत एव अविषयं भवति। तत् अविषयत्वादेव अनिरुक्तं भवति, निर्विशेषं भवति। विशेषश्च विकारः, अविकारञ्च ब्रह्म। ब्रह्मणि न कोऽपि विकारो वर्तते, अविकार्यञ्च ब्रह्म। सर्वविकारहेतुत्वात् तस्माद् अनिरुक्तम्। वस्तुतः स्वयं अविकारी सन् विकारीणां सर्वेषामपि कारणीभूतमस्ति। अतः विकाराणां सर्वेषां कारणीभूतत्वात् तद् अविकृतमस्ति। स्वयमपि यदि विकृतं स्यात् तर्हि तस्यापि किञ्चित् कारणान्तरम् अस्माभिः कल्पनीयं स्यात्, किन्तु तथा नास्ति। ब्रह्मणः एव कारणत्वम् उच्यते। तथा च एतादृश कार्यत्वपरम्परा अथवा कार्यकारणपरम्परा कुत्रचित् विश्रामं प्राप्नोति, तदेव ब्रह्म। अतः सर्वविकारहेतुत्वात् तस्मात् अनिरुक्तम्। तथा च ब्रह्म अनिरुक्तं, निर्विशेषं। यतः एवं तस्माद् अनिलयनम्। अनिलयनं नाम निलयनं नीडः आश्रयः। निलयनम् आश्रयः, न निलयनम् अनिलयनम्, अनाधारं निराश्रयं। नाम ब्रह्मणः किञ्चित् अन्यत् आश्रयान्तरम् अधिष्ठानान्तरं वा नास्ति, किन्तु जगद्विषये तु प्रपञ्चं प्रति ब्रह्म तत्र एकम् अधिष्ठानरूपं। तथा च सर्वविकारहेतुत्वात् तस्मात् अनिरुक्तम् इत्युक्त्वा ब्रह्मणः सर्व अधिष्ठानरूपेण कारणत्वात् तत् अनिलयनम् अस्ति। स्वयं अन्येषां कारणं, किन्तु स्वस्य कारणान्तरं नोपलभ्यते। अतः स्वयं अनिलयनं, तत् अन्येषां निलयनं, अन्येषाम् आधारः, स्वयं तु अनिलयनं, निराधारः। एतस्मिन् अदृश्ये अनात्म्ये अनिरुक्ते अनिलयने। नाम एतादृशे ब्रह्मणि, यच्च ब्रह्म अदृश्यम् अविकारम् अनात्म्यम् अशरीरम् अनिरुक्तं निर्विशेषम् अनिलयनं निराधारम्, अस्मिन् एतादृशे सर्वकार्यधर्मविलक्षणे। नाम सर्व विकारे विद्यमान सर्वेपि धर्माः अत्र निषिद्धाः भवन्ति। केऽपि धर्माः अत्र न सन्ति। सर्वकार्यधर्मविलक्षणे ब्रह्मणि इति वाक्यार्थः। नाम एतादृशे ब्रह्मणि अभयं प्रतिष्ठां विन्दते। अभयम् इति क्रियाविशेषणम्। अभयामिति वा लिङ्गान्तरं परिणम्यते। अभयां प्रतिष्ठां विन्दते इति वा, अथवा अभयम् इति वा क्रियाविशेषणं भवति। अभयामिति वा लिङ्गान्तरं परिणम्यते, प्रतिष्ठां स्थितिम् आत्मभावं विन्दते लभते। अर्थात् एतादृशे ब्रह्मणि साक्षात्कृते सति अभयं प्रतिष्ठां विन्दते। नाम प्रतिष्ठा नाम आत्मनि स्थिति, प्रकृष्टेन स्थितिः। तथा च प्रतिष्ठां स्थितिम् आत्मभावं विन्दते, प्राप्नोति। तथा च तदेव आत्मभावप्राप्तिरेव अभयस्य कारणं वर्तते इत्यर्थः। अथ तत्र यदा ह्येवैष एतस्मिन् उदरमन्तरं कुरुते इत्यादि आरम्भः। तत्र अथ तदा सः तस्मिन् नानात्वस्य भयहेतोः अविद्याकृतस्य अदर्शनात् अभयङ्गतो भवति। तत्र अथसोभयङ्गतो भवति इति मन्त्रः वर्तते। अथ सः अभयङ्गतः भवति। अथ अनन्तरम्, अनन्तरं नाम तदा, कदा, यदा सः अनिरुक्ते अनिलयने अभयं प्रतिष्ठां विन्दते तदा। तस्मिन् नानात्वस्य भयहेतोः अविद्याकृतस्य अदर्शनात्। यदा ब्रह्मणः साक्षात्कारः कृतः भवति तदानीं द्वैतस्य नानात्वस्य अदर्शनं भवति। तथा च यदा तस्य नानात्वस्य भयहेतोः, अर्थात् नानात्वमेव भयहेतुः, तर्हि भयहेतुरेव यदा नास्ति, नाम ब्रह्मसाक्षात्कारे सति भयहेतुभूतद्वैतस्य निषेधो भवति, द्वैतस्य अभावो भवति। अतः तादृशभयहेतोः द्वैतस्य अभावे सति तत्र अभयं प्रतिष्ठां विन्दते।
तस्य अभयं गतो भवति। अभयं गतो भवति नाम सः अभयं प्रविष्टः भवति इत्यर्थः। गतः नाम गच्छति इति न, अभयं प्राप्नोति इत्यर्थः। प्राप्नोति इत्यर्थे अत्र गतः इत्युक्तम्। अभयं गतो भवति। स्वरूपप्रतिष्ठो हि असौ यदा भवति तदा न अन्यत् पश्यति नान्यत् शृणोति नान्यद् विजानाति। नाम यदा स्वरूपे प्रतिष्ठति, ब्रह्मस्वरूपे यदा एषः विद्वान् प्रतिष्ठति तदानीं नान्यत् पश्यति नाम द्वैतं न जानाति। अतः यत्र नान्यत् पश्यति नान्यद् विजानाति स भूमा इत्यादिकं नाम यत्र अन्यत् पश्यति अन्यद् विजानाति तदल्पं तन्मर्त्यम् इत्यादिकं तत्र श्रुत्या एव प्रतिपाद्यते। तथा च यदा एकत्वज्ञानम् एकत्वसाक्षात्कारः तदानीम् अपरस्य आत्मनः भिन्नस्य कस्यचन दर्शनं न भवति इत्यतः भयहेतुत्वमेव नश्यति। अत एव सः अभयं प्राप्तो भवति। यदा तस्य स्वरूपप्रतिष्ठितः सः भवति तदानीम् असौ नान्यत् पश्यति नान्यत् शृणोति नान्यद् विजानाति। अन्यस्य हि अन्यतो भयं भवति। भयं कस्मात् भवति? अन्यस्य अन्यस्मात् भवति। न आत्मनः एव आत्मनो भयं युक्तम्। आत्मनः भयं न भवति। केवलम् आत्मानं पश्यति चेत् स्वयमेव आत्मनः भयं न भवति। तस्मात् आत्मैव आत्मनो अभयकारणं। तथा च अभयकारणं किम् इति चेत् आत्मैव नाम केवल आत्मदर्शनं यद्वर्तते, आत्मनः कैवल्यं यद्वर्तते तदेव अभयकारणं वर्तते। आत्मभिन्नं किञ्चित् सः द्वैतं पश्यति चेत्, ईषदपि पश्यति चेत् तदानीं भयं भवति इति अग्रे प्रदर्श्यते। सर्वतो हि निर्भयाः ब्राह्मणाः दृश्यन्ते सत्सु भयहेतुषु तच्च अयुक्तम् असति भयत्राणे ब्रह्मणि। तत्र ब्राह्मणाः नाम तत्र ब्रह्मज्ञानिनः द्रष्टार ब्रह्म ये अनुभूतवन्तः साक्षात्कृतवन्तः साक्षात्कृत ब्रह्म ये भवन्ति ते सर्वेपि निर्भयाः दृष्टा। निर्भया नाम लौकिक रागद्वेषादिरहिताः तत्र दृष्टाः। तत् कदा सम्भवति इति चेत् यद्यपि भयहेतुः वर्तते, जगत् संसारः समग्रसंसारो वर्तते, तेपि ब्रह्मज्ञानिनः संसारे आत्मज्ञानिनः संसारे एव वर्तन्ते। तर्हि भयहेतुत्वं यथा अस्माकं भयहेतुः वर्तते अन्यत्, अस्मात् भिन्नम् अन्यद् वर्तते, तद्वत् तेषामपि जगत् नाम इदं जगत् अस्ति चेदपि ते भयं न प्राप्नुवन्ति। कुतः इति चेत् तत्र अभयकारणं भयत्राणं ब्रह्म वर्तते। भयाद् यद् रक्षति तद् ब्रह्म वर्तते। अत एव तेषाम् अभयं नाम भयहेतोः सत्त्वेपि अभयं ते प्राप्तवन्तः। तेनैव ज्ञायते भयत्राणं किञ्चित्। भयत्राणं नाम कोऽर्थः? द्वैताभाव उपलक्षित अद्वैत स्वरूपभूतं यद् ब्रह्म तदस्ति इति ज्ञायते। तस्मात् तेषाम् अभयदर्शनात् अस्ति तदभयकारणं ब्रह्मेति। तथा च तेषां ज्ञानिनाम् अभयहेतुत्वादेव अभयदर्शनादेव तस्य ब्रह्मणः अस्तित्वं ज्ञायते। कदा असौ अभयङ्गतो भवति साधकः? कदा साधकः अभयङ्गतः भवति? यदा नान्यत् पश्यति, नान्यत् पश्यति आत्मनि च अन्तरं भेदं न कुरुते। तर्हि कदा साधकः अभयङ्गतो भवति इति चेत् यदा सः ईषदपि अन्तरं न कुरुते। अन्तरं नाम ब्रह्मणः अपेक्षया अहम् ईषदपि भिन्नः इति न चिन्तयति। ईषदपि न चिन्तयति इत्यर्थः। आत्मनो भेदम् ईषदपि न चिन्तयति। न अन्यत् पश्यति आत्मनि च अन्तरम्। अन्तरं नाम भेदः, भेदं न पश्यति न कुरुते ईषदपि। तथा उदरं नाम अल्पम् इत्यर्थः। उदरं नाम अल्पम्, अल्पमपि सः यदा अन्तरं न पश्यति ब्रह्मात्मनोः तदानीं सः अभयङ्गतो भवति। भेदं न कुरुते तदा अभयङ्गतो भवति इत्यभिप्रायः। यदा पुनः अविद्यावस्थायां हि यस्मादेषः अविद्यावान् अविद्यया प्रत्युपस्थापितं वस्तु तैमिरिकद्वितीयचन्द्रवत् पश्यति आत्मनि च एतस्मिन् ब्रह्मणि उदपि अरम् अल्पमपि अन्तरं छिद्रं भेददर्शनं कुरुते। अर्थात् यदा पुनः तद् विपरीततया उच्यते। यदि सः अभेदं पश्यति तदानीम् अभयं गतो भवति। यदि सः उदपि तत्र अरमपि, उदरम् इत्युक्ते उत् अरम्, उदरम् उत् अरम्, अरं नाम अत्यन्तम् अल्पमपि यदि सः अन्तरं छिद्रं भेददर्शनं कुरुते
आत्मनः स्वात्मनः ब्रह्मणः भेददर्शनं यावत्पर्यन्तं करोति सः ईषदपि तावत्पर्यन्तम् अवश्यमेव तस्य भयहेतुः वर्तते इति कृत्वा सः भयं प्राप्नोत्येव। यतः तत्र द्वितीयाद्वै भयं भवति इति श्रुत्यन्तरे दृश्यते। अतः द्वितीयत्वज्ञानं नाम स्वभिन्नस्य कस्यचन ज्ञानमेव भयहेतुर्भवति, रागद्वेषादि कारणं भवति। तद् यदा न भवति नाम तत्र अद्वितीय आत्मनः साक्षात्कारः यदा भवति अथवा सर्वात्मभावः यदा भवति तदानीम् ईषदपि यदा सः अन्तरं न परिगणयति आत्मनः अपेक्षया ब्रह्मणः तदानीं सः अभयङ्गतो भवति। यदा तु भेदं पश्यति तदानीम् अवश्यमेव तस्य भयं भवति, संसारदर्शनं भवति इत्यर्थः। भेददर्शनमेव हि अन्तरकारणं, तर्हि भेदं पश्यति तदेव अन्तरस्य कारणं वर्तते। अल्पमपि भेदं पश्यति इत्यर्थः। नाम अल्पमपि यदि सः भेदं पश्यति अर्थात् तस्य भेददर्शनं वर्तते इत्युक्ते अज्ञानं वर्तते इत्यर्थः, तत्कारणादेव तस्य संसारस्य अनुभवो भवति। अथ तस्मात् भेददर्शनात् हेतोः अस्य भेददर्शिनः आत्मनो भयं भवति। नाम भेददर्शनकारणं तस्य वर्तते, सा सामग्री अस्ति इत्यतः एव तस्य भेददर्शिनः आत्मनः भयं भवति। तस्मात् आत्मैव आत्मनो भयकारणम् अविदुषः, विदुषः आत्मैव आत्मनः अभयकारणम्, अविदुषस्तु आत्मैव आत्मनः भयकारणम्। तदेतदाह तद्ब्रह्म त्वेव भयं भेददर्शिनः विदुषः ईश्वरः अन्यः मत्तः अहमन्यः संसारी इत्येवं विदुषः भेददृष्टम् ईश्वराख्यं तदेव ब्रह्म अल्पमपि अन्तरं कुर्वतः भयं भवति। एकत्वेन अमन्वानस्य, अर्थात् तद् ब्रह्मैव भयकारणमपि भवति। कदा? यदा ईषदपि अन्तरं पश्यति तदानीं तदेव ब्रह्म तस्य भयकारणं। तत्र तस्मात् तद् ब्रह्मत्वेव भयं भेददर्शिनः विदुषः ईश्वरो अन्यः मत्तो अहमन्यः संसारी इत्येवं विदुषः भेददृष्टम् ईश्वराख्यं तदेव ब्रह्म अल्पम् अपि अन्तरं कुर्वतः भयं भवति। एकत्वेन अमन्वानस्य, एषः एकत्वेन न मनुते अतः तस्य एकत्वेन अमन्वानस्य तस्य भयं भवति। तस्मात् विद्वानपि अविद्वानेव असौ, यदि सः ईषदपि भेदं कुरुते तर्हि सः विद्वानपि भूत्वा अविद्वानेव भवति। योऽयम् एकभिन्नम् आत्मतत्त्वं न पश्यति उच्छेदहेतुदर्शनात् विच्छेद्य अभिमतस्य भयं भवति। तथा च अहं वस्तुतः नाशप्रतियोगी अस्मि इत्येवं विचिन्त्य सः सर्वदा भयं भवति। अपि तु आत्मनः नित्यत्वं यावत्पर्यन्तं सः न जानाति, अर्थात् ब्रह्मत्वेन रूपेण चिन्तयति चेदेव सः अहम् अविनाशी वा अरेयमात्मा अनुच्चित्य धर्मा इत्येवं प्रकारेण सः आत्मानं ज्ञात्वा अभयं गतो भवति। नो चेत् यावत्पर्यन्तं सः सांसारिकधर्मैः विशिष्टतया सः आत्मानं प्रति सः जानाति अनुभवति तावत्पर्यन्तं तस्य संसारधर्माः भवन्त्येव इति कृत्वा तस्य भयहेतुत्वं वर्तते एव। अनुच्छेद्यः हि उच्छेदहेतुः तत्र असति उच्छेदहेतौ अनुच्छेद्यो न तद्दर्शनकार्यं भयं युक्तम्। नाम यदि अहम् अनुच्छित्ति धर्म वर्ते तदानीं भयहेतुत्वमेव न भवति, भयहेतुरेव न भवति। उच्छित्तिरेव यदि न भवति चेत् तदानीं दुःखकारणीभूत अनित्यत्वमेव नास्ति इत्यतः नित्यत्वेन चिन्तयतः कदापि भयं न भवति। सर्वं च जगत् भयवत् दृश्यते। संसारः नाम भयरूप एव, रागद्वेषादिसहितः सः सर्वदा भयं जनयति। तस्मात् जगतः भयदर्शनात् गम्यते नूनं तदस्ति भयकारणम् उच्छेदहेतुः अनुच्छेद्यात्मकं यतः जगद्बिभेति। नाम जगत् सर्वदा भयभीतं वर्तते, भयविशिष्टं वर्तते इति दृष्ट्वैव ज्ञायते यत् सर्वेषामपि भयकारणं स्वयम् अनुच्छित्ति धर्मा यः वर्तते सः कश्चन वर्तते, अथवा तत् ब्रह्म इति किञ्चित् वर्तते। यद् ब्रह्म सर्वेषां भयकारणं किञ्च स्वयम् अभयरूपम् अस्ति इति ज्ञायते। तदेतदपि अस्मिन् अर्थे अपि एषः श्लोको भवति। नाम एवं रूपेण ब्रह्मास्तित्वं नानाविधलिङ्गैः अत्र साधितमस्ति। अतः सर्वे विदुषः अभयकारणत्वात् अविदुषां भयकारणत्वादपि लिङ्गेन तद् ब्रह्म भयकारणं यद् अविदुषां भयकारणं यद् ब्रह्म तदस्ति इति ज्ञायते। इति सप्तमः अनुवाकः अद्य समापितः।
श्वः आरभ्य श्वः कक्षा नास्ति परश्वः कक्षा भविष्यति श्वः कक्षा न भवति यदि अन्यस्मिन् समये कर्तुं शक्यते चेत् भवन्तः सूचयन्तु यतः प्रायः मे 7 दिनाङ्के प्रायः अथवा ततः किञ्चित् 8 वा 9 वा समापनीयमस्ति अतः यदि भवन्तः अन्यस्मिन् समये रिक्ताः सन्ति चेत् सूचयन्तु गणे नो चेत् श्वः नास्ति। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। धन्यवादः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।